येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिमं तोष्टूयमानोऽप्यगुणो विभुर्विजेतेतराम्। पूर्वार्धे गणितास्तस्य प्रत्यजातकथ्यन्ते सतीयाध्यायगोचर अस्तु। तत्र अहं स्मरामि, मम तु एवं वत धातोः आशङ्कायां सन्वक्तव्यः इत्यस्ति। तत् तनिपति दरिद्रादिभ्यः सनः इड्वा वाच्यः इति प्रसङ्गे वत धातुः पठितः। तत् पतितुमिच्छति इति विग्रहो न। तत्र आशङ्कायां सन्वक्तव्यः तावत्पर्यन्तं जातं वा इति अहं चिन्तयामि। अग्रेपि कदाचित् किञ्चित् उक्तं वा इति ततः किञ्चित् कथयामः। तत्र तनिपति दरिद्रादिभ्यः तनुधातोः तन्विस्तारे अनन्तरं पतन्द्रगतौ ततः दरिद्रादुर्गतौ एतेभ्यः धातुभ्यः परस्य सनः इडागमः वा स्यात् इत्युक्तम्। तनितुमिच्छति तितांसति तितनिशति तितंसति रूपत्रयं भवति इति उक्तम्। तनोतेर्विभाषा इत्येवम् उदायाः दीर्घः विकल्पेन विहितः। दीर्घपक्षे तितांसति, इडभावपक्षे दीर्घपक्षे तितांसति, दीर्घाभावपक्षे इडभावपक्षे तितंसति, इत्पक्षे तितनिषति इति रूपत्रयं तत्र साधितम्। तत्परम् अग्रे द्रक्ष्यामः। आशङ्कायां सन्वक्तव्यः इत्यस्ति। आशङ्का इत्युक्ते इदानीं पतितुमिच्छति, कूलं पिपतिषति इति उदाह्रियते। इच्छति इच्छति इति ज्ञानम्, इच्छा, कृतिः, यत्नः, एतत् त्रितयमपि चेतनस्य सम्भवति। इदानीं वृक्षः पिपतिषति, कूलं पिपतिषति इत्यादि प्रयोगाः कथं साधनीयाः? यतोहि तत्र पठितुमिच्छति पिपठिष्यति इत्यादौ इच्छति इति इच्छति क्रिया उच्यते। इच्छा च चेतननिष्ठा। एवं पिपतिषति इत्यत्र कथम् अचेतन इच्छा भवितुमर्हति? परन्तु प्रयोगास्तु सन्ति। कूलं पिपतिषति, वृक्षः पिपतिषति इति प्रयोगास्तु वर्तन्ते। कथम् एते प्रयोगाः निर्वाह्याः इति शङ्कायां भाष्यकारैरुक्तं सर्वस्य वा चेतनावत्वा इति।
सर्वेषां चेतनत्वं वर्तते इति एकं समाधानम् उक्तं। ततः पूर्वमेव इदम् आशङ्कायां सन्वक्तव्यः इत्यस्ति। अन्ते समाधीयते भाष्यकारैः सर्वस्य वा चेतनत्वात् इति। सर्वत्रापि चैतन्यम् आरोप्यते। चेतनत्वम् आरोप्य इच्छति इति वक्तुं शक्यते इति तेषाम् आशयः। पतितुम् इच्छति कूलं, कूले चेतनत्वम् आरोप्य एवं प्रयोगः कर्तव्यः इति समाधानम् उक्तम्। अनन्तरं तत्र आशङ्कायां सन्वक्तव्यः इति वार्तिकाचार्य आह। आशङ्का यदा शङ्का जायते, शङ्कायां तत्र भवति कथं विग्रहः वक्तव्यः। पठितुमिच्छति इतिवत् नास्ति, पतितुमिच्छति इतिवत् नास्ति। पतन्द्रगतौ इति धातोः शङ्कितपतनम् इत्यर्थे, शङ्कितपतनाश्रयः इत्यर्थे सन्प्रत्ययो भवति। सन्प्रत्ययः यदा भवति पतन्द्रधातोः कूलं पिबतिषति इति उदाहरणमस्ति इति चिन्त्यताम्। तत्र कूलं शङ्कितपतनम् इत्यर्थे। इदानीं पतिष्यति यदा, तथा अयं कदा प्रयोगः एषः इति चेत् वृष्टिकाले यदा प्रवाहः जायते, नदी पूर्णा वहति, तदा उद्गच्छति जलं कूले तटे, तदा कूले किञ्चित् पातो भवति। तदा यदा पतेत् इति शङ्का भवति तदा अयं प्रयोगः। पतितुमिच्छति इति नास्ति, पिपतिषति। कूलम् इदानीं पतेत् इति शङ्का यदा, सम्भावना यदा भवति, तदा एषः प्रयोगः क्रियते। कूलं पिपतिषति इति। शङ्कितपतनं कूलं, नद्याः कूलं तटं शङ्कितपतनम् इत्यर्थः। तदा सन्प्रत्यये सति पतन्द्रधातोः सन्प्रत्ययः तथा पत् सा इत्यस्ति। अयं धातुः सेट्, किन्तु सनिपति दरिद्रादिभ्यः सन इड्वास्यादिति इडागमः विकल्पेन विहितः इत्यतः इडागमः यदा जायते पत् इस इत्यस्ति। इदानीं सन्निगः इति सन्निमोह इत्येवं द्वित्वे अभ्यासकार्ये पत् इस, सन्यतः इति इत्थे पीपत् इस, इनः परत्वासत्वं पिपतिष इति रूपं भवति। पिपतिषति इति। यदा इडागमो न भवति तथा कथं रूपम् इति प्रसङ्गो वर्तते। तत्र उदाहरणान्तरमपि उच्यते। आशङ्कायां सन्वक्तव्यः इति अचेतने तु एवं, चेतनेपि क्वचित् आशङ्कायां सम्भवति। यदा मृङ् प्राणत्यागे इति धातुर्वर्तते, मृधातुः। तत्र श्वा मुमूर्षति, श्वा मुमूर्षति इत्यस्य कोऽर्थः? मर्तुमिच्छति इति न, शङ्कितमरणः श्वा इत्यर्थः। यदा विषादिकं भुङ्क्ते शुनकः, तदा तटस्थः पश्यति, तस्य विषभक्षणस्य परिणामः यथा जायते, जायमानो भवति, तदा तटस्थः पश्यति। ओ, सः चिन्तयति श्वा सम्प्रति मुमूर्षति, मरणं प्राप्नोति इति तस्य शङ्का आशङ्का भवति। तदा मुमूर्षति इति प्रयोगः। मृङ् प्राणत्यागे इति धातुः, तस्मात् आशङ्कायां सम्प्रत्ययः मृ स इत्यस्ति। इदानीम् अत्र अयं च अनिट् धातुः अध्यनगमां सनि इत्येवं दीर्घो जायते, मृ स। किन्तु अयं धातुः अनिट् इत्यतः इडागमो नास्ति, इको झल् इत्येवं किद्वद्भावो भवति। इको झल्, इगन्तात् परः जलादिः सन् कित्स्या इत्युक्तम्। तस्मात् इगन्तात् परत्वं वर्तते, इडागमः नास्ति इत्यतः जलादिः सन् लभ्यते, तस्मात् किद्वद्भावो भवति, अतः गुणादिकं न भवति। किन्तु अध्यनगमां सनि इत्येवं तत्र दीर्घः जायते अजन्तत्वात् धातोः, तदा मृ स इत्यस्ति। इदानीं
रूत इद्धातोः उदोश्च पूर्वस्य रूत इद्धातोः रूतः इत्यनुवर्तमाने ऋकारान्तस्य ओश्च पूर्वस्य ऋकारान्तस्य धातोः उकारादेशो ऋकारस्य उकारादेशो भवति रूत इद्धातोः उदोश्च पूर्वस्य अयम् ओष्ठ्यवर्णः मकारः तस्मात् ओष्ठ्यपूर्वः यः ऋकारः तत्र ऋकारस्य उकारादेशो भवति उकारस्य अण् इत्यतः उरण् रपरः इत्येवं रपरत्वं जायते तदा किं भवति मुर् इति जायते उर् इति आदेशो भवति ऋकारस्य स्थाने मुर् इति भवति इदानीं हलिचेति दीर्घः मूर् इति भवति मूर्सा रेफवान्तस्य धातोः उपधायाः इको दीर्घः स्यात् झलि इत्युक्तम् हल् अस्ति तस्मात् दीर्घः जायते मूर्सा इत्यस्ति इदानीं द्विर्वचनं भवति यद्यपि हलिचेति असिद्धकाण्डे वर्तते दीर्घः उदोश्चपूर्वस्य इत्येवम् उकारादेशः क्रियते खलु रपरत्वे सति रेफान्तत्वं भवति ततः हलिचेति उपधायाः दीर्घः क्रियते इदं च सूत्रम् असिद्धकाण्डे वर्तते तर्हि द्वित्वं कर्तव्यं वा हलिच इति दीर्घः कर्तव्यो वा इति चिन्तायां दीर्घ एव क्रियते पूर्वत्रासिद्धीयमद्वित्वे इति पूर्वं व्याख्यातं तत् न विस्मर्तव्यम् अतः द्वित्वे कर्तव्ये पूर्वत्रासिद्धिः नास्ति तत्र पूर्वत्रासिद्धे विद्यमानानां कार्याणां विषये द्वित्वं पूर्वकार्यं न भवति इत्युक्ते तत्र पूर्वशब्देन द्विर्वचनस्य ग्रहणं नास्ति अतः द्वित्विषये तेषाम् असिद्धत्वं नास्ति अतः पूर्वं दीर्घः क्रियते मूर् इति जातं मूर् स इदानीं द्वित्वे कृते मूर्मूर्सा पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः मू मूर् सा इदानीम् इणः परत्वेन इन् अत्र रेफः तस्मात् परत्वेन सनः सकारस्य षत्वं ततः मुमूर्ष इति अस्ति सनाद्यन्ता धातुः इति धातुत्वे अयं धातुः मृङ् प्राणत्यागे नित् तस्मात् आत्मनेपदी भवति पूर्ववत् सनः इत्येवं एवं पूर्ववत् सनः इत्येवम् आत्मनेपदं प्राप्तं तदा म्रियते लुङ्लिङोश्च इति सूत्रे तत्र परस्मैपदं विधीयते तेन सूत्रेण तत्रैव किञ्चित् एकं क्षणं सनो न इति अस्ति तत्र आत्मनेपदं विधीयते आत्मनेपदं विधीयते म्रियते लुङ्लिङोश्च शदे शितः इत्यस्ति सिद्भावी यः अस्ति तस्मात् आत्मनेपदं भवति अनन्तरं लुङ्लिङोश्च आत्मनेपदं भवति परन्तु सनो न इति उच्यते तत्र सन्नन्तात् आत्मनेपदं न इत्यस्ति अतः परस्मैपदमेव भवति यद्यपि आत्मनेपदयोग्यः आत्मनेपदी धातुः पूर्ववत्सनः इत्येवम् आत्मनेपदम् अत्र भवेदिति वक्तव्यं किन्तु सनो न इति वर्तते तस्मात् आत्मनेपदम् अत्र न भवति तस्मात् शेषात् कर्तरि परस्मैपदम् इत्येव भवति अतः मुमूर्षति इति रूपं भवति अत्र एतदवगतम् इति मन्ये एवं कूलं पिबतिशति इदानीं पतधातोः पूर्वं रूपमुक्तमस्ति पिपतिशति इति पिपतिशति शङ्कितपतनं कूलम् इत्यर्थः एतत् तनिपति दरिद्रादिभ्यः सनः वा स्यात् इति पक्षे इदं रूपं प्रदर्शितम् यदा तु इडागमो न जायते पत्तिति वर्तते पत्तिति अस्ति तदा इडागमः न भवति इति पक्षः पत् सा इत्यस्ति
इदानीम् एकं सूत्रं सनि मी माघु रभ लभ शक पत पदामच इस् इति सूत्रम्। सनि मी माघु रभ लभ शक पत पदाम अच इस्। अस्मिन् सूत्रे उपात्ताः ये धातवः तेषाम् अचः इस् आदेशः स्यात्। कदा? सनि। कीदृशे सनि? साधु सनि इति उच्यते। सस्यार्धधातुके इत्यतः सी इति वर्तते, तत् सनः विशेषणं। सनीति सप्तम्यन्तं वर्तते, सी इति वर्णवाचकं विशेषणं। तस्मात् यस्मिन् विधिः तदा तावल्ग्रहणे इत्येवं तदादिविधिर्भवति। ततश्च साधु सनिपरतः सूत्रोपात्तो न मी मी मा घु रभ लभ शक पत पद एतेषां धातूनाम् अचः इस् आदेशो भवति। प्रकृते पत् इति धातुः वर्तते, तदपि सूत्रे वर्तते। पत पद इत्यस्ति खलु, पत् इसादेशो भवति अचः। पत् इत्यत्र अकारः अस्ति अच्, तस्य स्थाने इसादेशः। एवञ्च पिस् तु पिस् तु सा इति जातम्। इदानीं स्कोस् संयोगाद्योरन्ते च इति एकं सूत्रम्। स्कोस् संयोगाद्योरन्ते च कोऽर्थः? पदान्ते जलिपरे च यः संयोगः तस्य आद्योः स्कोः लोपः स्यात्। अत्र जलिपरे इडागमः न भवति खलु, जलादिः संवर्तते। जलिपरे यः संयोगः सकारतकारयोः संयोगः तस्य आद्योः स्कोः लोपः स्यात्। अत्र सकारः अस्ति आदौ, तस्य लोपः। तदा किं जातम्? पि इति जातं, पित् इति जातं। तत्र पिसत् इदानीम् एतद् भवति, किं भवति? द्वित्वं भवति, सन्निगमः इति द्वित्वं भवति। पित् पितस। किन्तु एतद्विषये अभ्यासस्य लोपो भवति। अत्र लोपोऽभ्यासस्य इदमपि सूत्रं पठितमिति भाति। अत्र लोपोऽभ्यास अत्र इति सनिमीमा गुरपलपशकपत पदामजैः आपजप्रधानि दम्भ इच्छ मुचो कर्मकस्य गुणो वा एतत् सूत्रचतुष्टये विषये अभ्यासस्य लोपः स्यात्। अभ्यासस्य लोपे अस्ति पित् स पित्स इति जातं। सनाद्यन्ता धातवः पित्सति इति रूपं सिद्ध्यते। पित्सते पित्साञ्चकार पित्सिता पित्सिष्यते पित्सतो अपित्सत् पित्सेत् पित्स्यात् अपित्सीत् अपित्सिष्यत्। सन्नन्तम् अनेकाचिति कृत्वा तत्र निषेधादिकं नास्ति, इडागमः जायते। अस्तु इति दशलकारेषु एकैकं रूपम्। अनन्तरं प्रसङ्गात् अत्र सूत्रोपात्तानां धातूनां रूपाणि पश्यामः। ततः पूर्वं सनिपतिदरिद्रादिभ्यः सन इद्वा वक्तव्यः इत्यत्र सनधातुः दृष्टः, पतधातुः दृष्टः, दरिद्राधातुः अवशिष्टः। तत्र कोऽपि विशेषो नास्ति, तथापि एकवारं पश्यामः। दरिद्रा दुर्गतौ इति धातुः, दरिद्रा। तत्र अयं यद्यपि शेक्, अतः तत्र व्याकरणे इद्व्यवस्थायाम् आकारान्ताः सर्वेपि धातवः अनिटः। आकारान्ताः सर्वेपि धातवः अनिटः भवन्ति। परन्तु अयं दरिद्रा धातुः इन्निषेधं न प्राप्नोति। कथमुच्यते? आकारान्ताः अनिटः इति नोक्तं, किन्तु एकाच उपदेशेन उदात्तादिति सूत्रम् अवलोकयामः, धातुपाठांश्च परिशीलयामः, तर्हि आकारान्तः ये ये धातवः सन्ति ते सर्वे अनिटः इति लभ्यते। अतः सिद्धमर्थं सिद्धवत्कृत्य मया उच्यते आकारान्ताः अनिटः भवन्ति। आकारान्ताः अनिटः इति वचनं तु नास्ति, किन्तु तेषां मध्ये दरिद्रा इति धातुस्तु इन् निषेधं न प्राप्नोति, अनेकात् तेषां। तस्मात् सेट्
किन्तु दरिद्रितुमिच्छति इत्यत्र सन्प्रत्ययः यदा क्रियते दरिद्रितुमिच्छति वा अथवा आशङ्कायां वा भवतु अयं दरिद्रत्वं प्राप्नोति इति आशङ्का भवति चेदपि चिन्ता नास्ति दरिद्रत्वं को वा इच्छति आशङ्कायां सन् भवतु नाम तदपि भवितुमर्हति दरिद्रा सा इति वर्तते इडागमे प्राप्ते सनिपति दरिद्रादिभ्यः सनः इड्वा वक्तव्यः इत्येवम् इडागमः विकल्पेन भवति इट्पक्षे दरिद्रा इसा इदानीं संयमो इति द्वित्वं द्वित्वे हृदि दर् इत्यस्य द्वित्वं प्रथमस्य एकाचः द्वित्वं वक्तव्यं तस्मात् दर् दरिद्रा इसा इति जाते पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः अभ्यासे चर्चे एतेषु कार्येषु कृतेषु संयतः इति युक्ते दिदरिद्रा स दिदरिद्रा इसा इत्यस्ति इदानीम् आतो लोप इति च इडागमः अत्र अस्ति तस्मात् आकारस्य लोपः जायते दिदरिद्र इसा दिदरिदृश दिदरिदृशति इति रूपं सिद्ध्यति यदा इडागमः न भवति तदा तो दिदरिद्रा सती इति रूपं कोऽपि विशेषो नास्ति आकारस्य रूपो नास्ति इति विशेषः इदं समाप्तम् अनन्तरं सूत्रे उपात्ताः शनि मी मा घु रभ लभ शक पता पदा मद इति केषां धातूनां ग्रहणं तत्र इति चेत् मी इत्यनेन मी इति वर्तते प्रथमं तत्र डुमी प्रक्षेपणे इति धातुः मी धातुः डुमी प्रक्षेपणे तस्मात् धातोः सन् प्रत्ययः अनन्तरं मी हिंसायाम् इति धातुः तस्मादपि सन् प्रत्ययः इदानीं मी इति दीर्घान्तो वर्तते मी इति अयं मी डुमी प्रक्षेपणे इति यो धातुः सः एकाच अजन्तः इति कृत्वा एकाच उपदेशेन दात्तादित्येवं सनः इडागमः न भवति इति निषिध्यते ततश्च झलादिः संलभ्यते अध्यनगमां सनि इत्येवं दीर्घे सति मी रूपं प्राप्नोति सः तस्मात् यश्च स्वयं मी रूपं प्राप्तवान् अस्ति मी रूपः धातुर्वर्तते मी हिंसायामिति सः एवं डुमी प्रक्षेपणे इत्यस्मात् सनि सति दीर्घे सति मी इति रूपं भवति तयोरुभयोरपि मी इत्यनेन ग्रहणं सूत्रे अतः उभयोरपि धात्वोः मी इत्यनेन ग्रहणात् सनिमीमा गुरपलपशकपतप्रामते इस् इत्यनेन अचः इसादेशो भवति उभयत्रापि तदा उभयत्रापि किं जातं मिस् इति जातम् ईकारः मिस् जातः ईकारस्य स्थाने इस् इति आदेशः ततः मिस् सा संज्ञोः इति द्वित्वं मिस् मिस् सा मिस् मिस् सा इदानीम् अत्र इसादेशः कृतः इत्यतः पूर्वम् अत्र लोपोऽभ्यासस्य इति सूत्रं पठितं तेन सूत्रेण अभ्यासस्य लोपः जायते मिस् सा इति अस्ति अत्र सस्यार्धधातुके इत्येवं तकारादेशो भवति साधु प्रत्ययप्रतः साधु आर्धधातुके प्रतः सकारस्य तकारादेशः सस्यार्धधातुके तकारादेशे सति मित् सा इति जातम् इदानीं लटितपिशपि पररूपे मित्सति इति रूपं भवति मित्सति इति एकं रूपं यतोहि डुमिञ् प्रक्षेपणे इति वर्तते खलु मेञ् हिंसाय उभयत्रापि इदानीं स्वरिते ञित्वात् आत्मनेपदत्वं कदाचित् भवति आत्मगामिनिक्रियापदे आत्मनेपदित्वं यदा आत्मनेपदयोग्यः धातुर्भवति तदा पूर्वोत्सनः इत्युक्तत्वात् मित्सते इति रूपं नास्ति चेत् मित्सति इति रूपं भवति
रुमी प्रक्षेपणे मी आभ्यां सन्प्रत्ययः कृतदीर्घस्य मिनोतेरपि मी रूप अविशेषात् इस् इति लिखितम्। सस्सीति तः मित्सति मित्सते। अनन्तरं द्वितीयः धातुः सूत्रे उपात्तः मा इति वर्तते। मा धातुः मा धातोः मा माने इति एको धातुर्वर्तते। मा इत्यनेन त्रयाणां धातूनां गतम्। मा माने इति स्वतः मा धातुः स्वभावतः मा अकारान्तः धातुः। अनन्तरं मेङ् इति धातुर्वर्तते। मेङ् प्रणिधानम्। अनन्तरं माङ् इति धातुः। माङ् धातोः अनुबन्धलोपे सति मा रूपम्। मेङ् धातोरपि उदीचां माङो वितिहारे इत्येवम् आत्वे मा रूपं भवति तस्य। एवञ्च त्रयाणां धातूनां ग्रहणं मा माङ् मे इति त्रयाणां धातूनां मा इत्यनेन मा इति निर्देशः सूत्रे। तस्मात् मातुमिच्छति इत्यर्थे मा धातोः सन् प्रत्यये सति अनेन शनिमीमाघुरफलभ इत्यादि सूत्रेण इसादेशो भवति। तत्रापि मिस् इति जातम्। सन् प्रत्ययः पूर्ववत् प्रक्रिया संनिगमो इति द्वित्वे फलादिशेष इत्येव अभ्यासकार्ये सस्यार्धधातुके अभ्यासलोपे अत्र लोपोऽभ्यासश्चेति सस्यार्धधातुके इत्येवं तकारादेशे मित्सति इति रूपं मा माने इत्यस्य मित्सति इति रूपम्। अनयोः धात्वोः निधनबन्धकत्वेन नकारानुबन्धत्वेन नित्वे सति आत्मनेपदित्वं भवति इत्यतः पूर्ववत्सनः इत्येवम् आत्मनेपदित्वं भवति मित्सते इति रूपम्। मेङ् माङोः माङ् मेङोः मित्सते इति रूपम्। मा इत्यस्य मित्सति इति रूपम् इति स्थितिः। अनन्तरं शनि मीमा घु इति वर्तते। घु इत्यनेन घुसंचकधातवः गृह्यन्ते। तत्र दाधाघ्वदा इति सूत्रमस्ति। घुसंज्ञकाः धातवः दारूपाः धारूपाश्च धातवः घुसंज्ञास्युः दापदैपौ विना इति सूत्रार्थः लिखितः। दारूपाः इत्युक्ते डुदाय दाने दाण दाने दो अवखण्डने एते त्रयः धातवः आत्वे कृते दारूपं लभन्ते दो अवखण्डने इत्यपि। दारूपाः एते धातवः। धारूपाः इत्युक्ते धेट् पाने दुधायि धारणपोषणयोः। धेट् पाने इत्यत्रापि आत्वे सति धारूपं भवति इत्यतः तस्यापि ग्रहणम्। एवञ्च पञ्चानां धातूनां घुसंज्ञा वर्तते। घुसंज्ञायां सत्यां घु ग्रहणेन शब्देन तेषां ग्रहणम्। आदौ तत्र दो दाणोः दो अवखण्डने एवं दाणधातुः तयोः ग्रहणं दा इत्यनेन दा दा इति ग्रहणम्। दातुमिच्छति इत्यर्थे सन् प्रत्यये अयमनिट् धातुः इडागमः नास्ति सारिः संलभ्यते। तस्मात् सनिमीमाघुरफलभशकपथपदामचैसित्येवम् इसादेशे सति दिस् इति भवति। इतः परं द्वित्वे अभ्यासलोपे दिस् सा सस्यार्धधातुके इति तकारादेशे दित्स ति इति रूपम्। दो एवं दाण् उभावपि परस्मैपदिनौ तस्मात् दित्सति इति रूपं भवति। देङ् देङ् रक्षणे इतोपि एकः धातुः परित्यक्तः चत्वारः धातुः देङ् रक्षणे इत्यस्ति दयते इति। तस्मात् धातोः तत्रापि देङः ङित्वात् परस्मैपदी सः इत्यतः दित्सते आत्मनेपदी इत्यतः तित्सते इति रूपं भवति। दाय् धातुः यः अस्ति दुदाय् दाने इति सः नित्यतः आत्मगामिनि क्रियाफले आत्मनेपदं परगामिनि क्रियाफले परस्मैपदं च भवति।
यदा आत्मनेपदे पदयोग्यः धातुः तदा पूर्ववत्सनः इत्येवम् आत्मनेपदित्वं दित्सते तदभावे दित्सति इति रूपं भवति इति प्रक्रियायां कोऽपि विशेषो नास्ति। मित्सते दित्सते अभ्यासस्य लोपो भवति इति आनुकूल्यम् अत्र। अनन्तरं शनिमीमाघ्घु दुधाय् धारणपोषणयोः इति धातुर्वर्तते। तत्रापि धा इत्यवस्थायां धातुमिच्छति इत्यर्थे धा सन् प्रत्ययः धा स इति जाते गुसंज्ञा वर्तते खलु तत्र सनिमीमागु इत्यनेन अयमनिट् तस्मात् जलादिः सन् लभ्यते साधु सादिः सन् प्रत्ययः अस्ति अतः तस्मिन् परतः सनिमीमागु इत्यादिना इसादेशो भवति धिस् इति भवति ततः धिस् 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 इत्यादि अभ्यासकार्ये अत्र लोपोऽभ्यासस्य इत्येवं लोपे धित्सति इति रूपं भवति। धेट्पाणे इत्यत्र आदेश उपदेशेषति इति आत्वे सति तत्रापि धित्सति इत्येव रूपं भवति इति रूपे भेदो नास्ति। धित्सति धित्सते धायः धेटः धित्सति इत्येव रूपम्। अनन्तरं रभराभस्य इति रूपमस्ति। रभराभस्य रभते इति खलु अस्ति रभते रम्भयति रभते इति रब्धुमिच्छति आरब्धुमिच्छति इति ग्रन्थादौ मङ्गलं क्रियते ग्रन्थस्य आरम्भः कर्तव्यः तदा मङ्गलं क्रियते प्रारिप्सितम् इति उच्यते। प्रारिप्सितस्य विघ्नविघाताय प्रारिप्सितस्य प्रारब्धुम् इष्टस्य ग्रन्थस्य विघ्नविघाताय निर्विघ्नेन समाप्तये मङ्गलं क्रियते इत्यादि उच्यते। प्रारिप्सितं सः शब्दः सन्नन्तः। इदानीं रभधातोः सन् प्रत्ययः अयम् अनिट् धातुः रभराभस्य इति धातुः अतः इदानीं सादिः सन् प्रत्ययः लभ्यते। सनिमीमाघुरभलभशकपथपदामच इत्येवम् अचः अकारस्य इसादेशो भवति इत्यतः ऋभु इति लब्धम्। इदानीं ऋभु ऋभिति जाते संज्ञकोः इति इत्युक्ते ऋभु ऋभु स पूर्वोऽभ्यासः अत्र लोपोऽभ्यासस्य इति अभ्यासलोपः ऋभु स इदानीं करिचेति चर्तुं ऋप्स पूर्ववत्सनः इति आत्मनेपदं ऋप्सते इति रूपं भवति। ऋप्सते एवं दुलभश्प्राप्तौ इत्यस्ति लभधातुः अयमपि आत्मनेपदी लभते लभेते लभन्ते लब्धुमिच्छति इत्यर्थे सन् प्रत्ययः रभधातुवत् रूपं भवति। तस्य अचः अयमपि अनिट् धातुः सादिः सन् लभ्यते अचः इसादेशो भवति लिस् इति लिस् किं भवति अच इस् इत्यस्ति। सर्वत्र इदं मया न उक्तं स्कोसंयोगाद्योरन्ते च इति वक्तव्यं। स्कोः यतोहि इसादेशः खलु भवति रभ इत्यत्र इस् ऋषभु इति जातः अचः इसादेशः स्कोर् इति सलोपः भवति स्कोसंयोगाद्योरन्ते सकारस्य लोपे रिभीति भवति अत्रापि लिभिति भवति ततः लिप्सते इति रूपं भवति। करिचेति चर्चे अत्र लोपोऽभ्यासः इति अभ्यासस्य लोपे लिप्सते इति रूपं भवति। अनन्तरं शतदृधातुः सनिमीमाघुरभ लभ शक इति शक इत्यस्ति तत्र धातुद्वयं वर्तते। शकदृशक्तौ शकमर्शने धातुद्वयं वर्तते। शक्तुमिच्छति शतधातोः सन् प्रत्ययः तदा अनेन सूत्रेण अयमपि अनिट् प्रत्ययः इति कृत्वा अनिट् धातुः इति कृत्वा सनः इडागमः न जायते सादिः सन् प्रत्ययः लभ्यते। सनिमीमाघुरभलभशकपथपदामच इत्येवं शीस् को इति जातम्। इदानीं सकारककारयोः संयोगो वर्तते। जलादिः प्रत्ययः अस्ति जल् वर्णः अस्ति जलिपरे यस्य संयोगः
तस्य आद्योः सकारककारयोः लोपः सकारस्य लोपः तदा शी क स इन्कुभ्यां परत्वेन ककारात् परत्वेन सनः षत्वं कषयोर्योगः क्षः तदा शिक्ष इति जातम् शिक्षति इति भवति एकः शकृन्द्र शक्तौ इति सः शिक्षति इति रूपं प्राप्नोति यः शकवर्षणे दिवादिः अस्ति सः स्वरिचेत् इत्यतः रूपद्वयं भवति शिक्षते शिक्षति शिक्षविद्योपादाने इत्येव धातुर्वर्तते साक्षात् तद्वद्रूपं भवति अत्र अतः जागरूकतया ज्ञातव्यं भवति अस्तु अनन्तरं पत् धातुः अस्य इदानीं क्रमे प्राप्तः इति कृत्वा एकवारं स्मार्यते पूर्वमेव पूर्वं पिपतिषति इत्यत्रैव इडभावे किं रूपं भवति इति दृष्टमेव तत् सन्दर्भात् इदानीं क्रमप्राप्तत्वात् उच्यते पिच्छति इति अनन्तरं पद इति धातुर्वर्तते पदधातोः पिच्छते इति रूपं भवति पदगते पद्यते इति रूपं खलु आत्मनेपदी पूर्ववत्सनः इत्येवं सन्नन्तात् आत्मनेपदे पिच्छते इति रूपं भवति अनन्तरम् एतावता सूत्रोपात्ताः धातवः सम्पन्नाः राधो हिंसायाम् इति एको धातुर्वर्तते राधो हिंसायाम् तत्र राधः हिंसार्थकस्य राधधातोः राधो कर्मकात् वृद्धावेव इत्यपि अस्ति धात्वन्तरं राधहिंसायां राधः हिंसायां राधहिंसायां हिंसार्थकराधधातोः सन् प्रत्यये सति राद्धुमिच्छति इत्यर्थे राद्धुमिच्छति इत्यर्थे सन् प्रत्ययः अयमपि अनिट् तस्मात् सादिः संलभ्यते किन्तु सूत्रे तस्य ग्रहणं नास्ति अतः वार्तिकेन उच्यते हिंसार्थकराधधातोः सनि इस्वाच्यः इति इसादेशो भवति अचः आकारस्य तदा किं भवति री स ध स अत्रापि इदानीं स्वस्नियोगाद्योरन्ते च इत्येवं सकारस्य लोपे री ध स रिध स इति जाते खरि चेत् चर्त्वे खरि चेत् चर्त्वे रित्स इति भवति रित्स इदानीं द्वित्वे इसादेशविषये अत्र लोपोऽभ्यासस्य इति वक्तव्यम् यतोहि सनिमीमागु इति सूत्रेव एतद् वार्तिकं पठितम् इत्यतः अत्र लोपोऽभ्यासस्य इति सूत्रस्य विषयः भवति एषः तस्मात् अभ्यासस्य लोपः जायते अभ्यासस्य लोपे रित्सति रित्सति इति रूपं भवति परन्तु हिंसायाम् इत्युक्तं खलु यदा हिंसार्थकत्वं भवति तदा एव रित्सति इति रूपम् यदा हिंसार्थकत्वं नास्ति तदा यदा आङ् इति उपसर्गः योज्यते उपसर्गेण धात्वर्थो बलादन्यत्र नीयते प्रहाराहार संहार विहार परिहारवत् इति अस्ति उपसर्गयोगे सति धातोरर्थः भिद्यते धात्वर्थेव सः उपसर्गः अभिनवस्य अर्थस्य द्योतको भवति तदा आङ् उपसर्गपूर्वकराधधातुः हिंसाय न भवति पूजार्चको भवति आराद्धुमिच्छति इत्यर्थे तदा तु इसादेशो नास्ति आराद्धमिच्छति इत्यर्थे अनः इडागमो नास्ति चेदपि इसादेशो नास्ति हिंसार्थके हिंसार्थको न अतः आ राध तत्र संज्ञको इति द्वित्वे राध राध स पूर्वोऽभ्यासः हरादिशेषः ह्रस्वः ततः संज्ञतः इति इत्वम् आरि राध स खरिचेति चर्त्वे आरिरात्सति आराद्धुमिच्छति आरिरात्सति पूजयितुमिच्छति इत्यर्थः आरिरात्सति
इति रूपं भवति। अनन्तरम् अत्र लोपोऽभ्यासस्यादि सूत्रविषय अभ्यासरूपस्य विषयभूतानि चत्वारि सूत्राणि उक्तानि सनिमीमाघु इति। सनिमीमाघुरबलवशकपथ पदामचैः आपज्ञप्रधामि दम्भ इत्य मुचो कर्मकस्य गुणो वा इति। अन्तिमं सूत्रं पश्यामः। मुचिन्द्र मोक्षणे इति धातुरस्ति। मुञ्चति इति रूपं प्राप्नोति एषः। तत्र मोक्तुमिच्छति। मुचिन्द्र धातुः मुच् धातुः मोक्तुमिच्छति इत्यर्थे सन् प्रत्ययः। इदानीं मुचो कर्मकस्य गुणो वा अयम् अनिट् धातुः तस्मात् इडागमो नास्ति। सादिः संलभ्यते। साधु सनि परे सनिमीमागो चेत् सनि इति वर्तते। तस्यार्धातुकमिति सीति वर्तते। साधु सनि परे मुचि धातोः गुणः भवति अकर्मकस्य इत्युक्तम्। अयं सकर्मकः अकर्मकः सकर्मकोऽपि भवति अकर्मकोऽपि भवति। यदा अकर्मकः तदा गुणः जायते। गुणः जायते तदा मोच्। अरे गुणः स्वयमेव जायते खलु किमर्थम् अपूर्वः गुणः विधीयते इति चेत् मुच इत्यत्र उकारः अस्ति। सत इक् हलन्ताच्च इति सूत्रमस्ति वर्यते। इक्समीपात् हरः परः जलादिः इडागमो न भवति। जलादिः संलभ्यते। इक्समीपात् धलः परः जलादिः सन् कित्स्या इत्युक्तम्। अतः किद्वद्भावे सति किति चेत् गुणनिषेधः प्राप्तः। अतः गुणः न भवति। अतः अत्र गुणः विधीयते विकल्पेन। यदा गुणो भवति तदा मोच् इति जातं। मोच् स मोच् मोच् स। इदानीम् अत्र लोपोऽभ्यासस्य इति अभ्यासस्य लोपः। मोच् स चोः कुः इति कुत्वं तदा मोक्ष मोक्षति मोक्षति भक्तः मोक्षति इत्यर्थः। अयम् अकर्मकः भक्तः मोक्षति। मोक्षते इति वर्तते आत्मनेपदम्। अयं मुञ्चते मुञ्चति उभयपदी वा मोक्षते मुमुक्षते इति वर्तते। एकं क्षणम्। अत्र आत्मनेपदविधायकं किमपि अस्ति वा कोऽपि स्मरति चेत् वक्तुमर्हति। मुचिन्द्र इति एकः धातुः वर्तते उभयपदी। अयम् तुदादिगणीयः उभयपदी अस्ति। मुच् इति एकः धातुः मुञ्चति इति सा आत्मनेपदी वर्तते दृश्यते। भ्वादौ विद्यमानः मुचि कल्कने इति धातुः वर्तते। सः धातुः आत्मनेपदी एवम्। अतः अत्र आत्मनेपदं दृश्यते। तर्हि मया मुचिन्द्रमोक्षणे इति दत्तं तन्न स्यात्। अस्तु मोक्षते यदा तु गुणः न भवति। गुणः यदा गुणो मुचो कर्मस्य गुणो वा इत्युक्तं गुणपक्षे अत्र लोपोऽभ्यासस्य इत्यस्य विषयः। यदा गुणो न भवति तदा तु अभ्यासलोपः न जायते। मुमुक्षते मुमुक्षते तत्र किञ्चित् कश्चन विशेषः वर्तते। मुमुक्षते वा वत्सः स्वयमेव कर्मकर्तरि प्रयोगः। मोक्षते मुमुक्षते वा वत्सः स्वयमेव इत्यस्ति। कर्मकर्तरि प्रयोगो वर्तते एषः। कर्मकर्तरि प्रयोगे
इदानीम् अवगतम्। किञ्चित् विशेषः, कश्चन विशेषः, मुचि कल्कने इति धातुर्न, मुचीन्द्रधातुरेव स्वीक्रियते। कथम् अकर्मकः जायते? किञ्चिदिव कथयामि अहम्। इदानीं चैत्रः तण्डुलं पचति, चैत्रः स्थाल्यां काष्ठैः तण्डुलं पचति इति वर्तते। एकैकस्मिन्नपि कारके स्वीयव्यापारो वर्तते। विवक्षातः कारकाणि भवन्ति इति तु जानन्ति भवन्तः। यदा यदीयः व्यापारः धात्वर्थत्वेन विवक्ष्यते तदा तस्य कर्तृत्वम्। इत्युक्ते स्थाली पचति, काष्ठानि पचन्ति इत्यादि प्रयोगाः सन्ति। कदा स्थाली पचति इति प्रयोगः? सौकर्यातिशयं द्योतयितुम् एतादृशप्रयोगाः दृश्यन्ते, लोकेऽपि दृश्यन्ते। यदा चैत्रः चेतनः पाककार्यम् आरभते तरुतरत्वात् स्थाल्याः चैत्रव्यापारः अधिकः नापेक्षितः। ईषद्व्यापारः चैत्रस्य यदा भवति तदा स्वयमेव ओदनः पक्वो भवति। इत्युक्ते स्थाल्याः महिमा सः अस्ति, तनुतरत्वात् शीघ्रं पाको जायते। तदा सौकर्यातिशय द्योतनाय स्थाली पचति इति प्रयोगः। स्थाली पचति इति पचति इत्यत्र स्थालीनिष्ठव्यापारः, सम्भवनव्यापारः, धारणव्यापारो वा सः पच धातुना विवक्षितः। इदानीं पच धात्वर्थः। विकृत्यनुकूलव्यापारः यः अस्ति सः इदानीं सः व्यापारः स्थालीनिष्ठव्यापारः उच्यते। स्थाल्याः कर्तृत्वं स्थाली पचति। एवं काष्ठगतव्यापारस्य, काष्ठानि अत्यन्तं शुष्कानि सन्ति चेत् अग्निसंयोगे सत्येव अत्यन्तं प्रकर्षेण ज्वलन्ति काष्ठानि। तदा चैत्रव्यापारः, कर्तृव्यापारः अधिकतया नापेक्षितः इति सौकर्यद्योतनाय काष्ठानि पचन्ति इति प्रयोगः। तथा काष्ठनिष्ठव्यापारः एव धात्वर्थत्वेन गृह्यते काष्ठानां कर्तृत्वम्। एवं सर्वेषु व्यापारेषु कारकेषु स्वीयव्यापारः अस्ति। तत्र कर्मणि यो व्यापारः, तण्डुलं पचति इति खलु वर्तते, कर्मणि यः व्यापारः अस्ति स च व्यापारः। कर्मणि कः व्यापारः अस्ति? तण्डुले मृदुविषतत्वं जायते खलु यदा पाकः क्रियते। चैत्रीयव्यापारः यदा भवति विकृत्यनुकूलः तदा मृदुविषतत्वं जायते। तत्तोदकप्रस्वेदनजनित मृदुविष तत्तोदकप्रस्वेदनजनित प्रशिथिलावयवत्वात्मकं मृदुविषतत्वम् इति बालवर्मायां लिखितमस्ति। तथा मृदूभवनम् इति व्यापारः अस्ति खलु, अथवा विक्लेदनम् इति व्यापारः यः अस्ति सः इदानीं कर्मनिष्ठः व्यापारः। कर्मनिष्ठः व्यापारः यदा धात्वर्थत्वेन स्वीक्रियते, पचिधात्वर्थत्वेन, प्रधानधात्वर्थत्वेन स्वीक्रियते तदा कर्मणः कर्तृत्वं भवति। तण्डुलं पचति इत्यत्र तण्डुलनिष्ठव्यापारः पचिधात्वर्थत्वेन यदा विवक्ष्यते तदा तण्डुलस्य कर्तृत्वं भवति। किञ्चित् वैलक्षण्यं नाम इतरकारकनिष्ठव्यापारः यदा प्रधानधात्वर्थत्वेन गृह्यते तदा स्थाली पचति, काष्ठानि पचन्ति, दर्वी पचति इति प्रयोगः। किन्तु कर्मणः व्यापारः यदा धात्वर्थत्वेन विवक्ष्यते तदा तण्डुलः पचति इति न, तदा कर्मवत् कर्मणा तुल्यक्रियः इति एक आत्मनेपदम् इत्यादिकं तत्र भवति, विधीयते। अन्यत्र आत्मनेपदं न, कर्मणा तुल्यक्रियः कर्ता कर्मवद् भवति इति उच्यते, तदा आत्मनेपदं भवति। कर्मगतव्यापारः धात्वर्थत्वेन यदा वीक्ष्यते, अतः कर्म यदा कर्तृत्वेन विवक्ष्यते इत्युक्ते प्रधानधात्वर्थव्यापारः कर्तृनिष्ठः, प्रधानधात्वर्थव्यापाराश्रयत्वं स्वातन्त्र्यं, स्वतन्त्रः कर्ता इत्युक्तम्। अतः कर्म तण्डुलाः, तण्डुलनिष्ठव्यापारः प्रधानधात्वर्थत्वेन यदा विवक्ष्यते तादृशव्यापाराश्रयत्वेन तण्डुलस्य तदा
कर्तृत्वं भवति एवञ्च कर्म एव कर्तृत्वेन विवक्ष्यते तदा आत्मनेपदं विधीयते तण्डुलः पच्यते स्वयमेव इति पठ्यते प्रकृते मोक्षते वत्सः इत्यस्ति वत्सं मुञ्चति मोक्षते वत्सः वत्सं मुमुक्षति मोक्षति इत्यस्ति वत्सं मोक्षति परन्तु वत्सः स्वयमेव मुच्यते चैत्रः गोपः वत्सं मोक्षति चैत्रः वत्सं मोक्षति मोक्षति इति तदा न प्रयोगः कुतः अकर्मकत्वं नास्ति मोक्तुमिच्छति यदा वत्सतिष्ठ व्यापारः धात्वर्थत्वेन विवक्ष्यते तदा कर्मभूतस्य वत्सस्य कर्तृत्वं भवति कर्मकर्ता भवति तदा अकर्मकः जायते इदमपि ज्ञातव्यमस्ति अतः बहु ज्ञातव्यमस्ति विस्तरेण न कथयामि स्थाली पचति काष्ठानि पचन्ति चैत्रः पचति इत्यादौ सर्वत्र सकर्मकत्वं लभ्यते चैत्रस्तण्डुलं पचति स्थाली तण्डुलं पचति काष्ठानि तण्डुलं पचन्ति एवं प्रयोक्तुं शक्यते किन्तु तण्डुलः तण्डुलं पचति इति नास्ति कर्मान्तरं नास्ति तत्र तण्डुलनिष्ठव्यापारः यदा धात्वर्थत्वेन विवक्ष्यते तदा धातुः अकर्मक एव जायते विक्लित्तिरेव व्यापारः खलु सः कर्तनिष्ठव्यापारः इदानीम् अतः विक्लित्यनुकूलव्यापारः इति न विक्लित्तिरेव व्यापारः सः अतः धात्वर्थे अन्तर्भूतत्वात् अकर्मकः जायते धातुः तद्वत् प्रकृतेऽपि चैत्रः वत्सं मोक्तुम् इच्छति मोचितुम् इच्छति इत्यर्थे मुचिद्रधातोः सन्प्रत्ययः यदा क्रियते वत्सस्य वत्सनिष्ठव्यापारः धात्वर्थत्वेन यदा गृह्यते तदा कर्मकर्तरि प्रयोगः अयं भवति कर्मकर्तरि आत्मनेपदमेव भवति एवम् आत्मनेपदमत्र अकर्मकश्च जायते तदा मुचिधातोः गुणे सति मोक्षते वत्सः स्वयमेव गुणः न भवति यदा तदा अत्र लोपोऽभ्यासस्य इति न भवति तावदेव अन्यत् सर्वं पूर्ववत् मुमुक्षते वत्सः स्वयमेव इति प्रयोगः यदा सकर्मकः जायते वत्सनिष्ठकर्मत्वं कर्मत्वमेव भवति तत्र व्यापारः धात्वर्थत्वेन न विवक्ष्यते तदा तु चैत्रः वत्सं मुमुक्षति इति प्रयोगः मुचोकर्मणस्य गुणो वा एतद् अवगतम् इति चिन्तयामि अथवा विवरणम् अपेक्षते चेत् एकवारं चिन्तनं कृत्वा कथयन्तु मुचोकर्मकस्य गुणो वा साधूसनी गुणः वा स्यात् मुचः अकर्मकस्य मुचधातोः गुणः वा स्यात् अभ्यासलोपः मोक्षते मुमुक्षते वा वत्सः स्वयमेव अकर्मकस्य किं मुमुक्षति वत्सं कृष्णः इति अनन्तरं न वृद्भ्यश्चतुर्भ्यः इत्यस्ति ऋतुवर्तने इति धातुः तदत्र विरिरंसामि विरन्तुमिच्छामि हरि ओम् हरि ओम् श्रूयते आं महोदय श्रूयते उक्तः विचारः किञ्चित् मनसि धृतः आम् यदि संशयाः स्युः तर्हि विचिन्त्य श्वः पृच्छन्तु अवश्यं महोदय अधुना मङ्गलं कुर्मः आम् श्रोत्रार्हन्ति जनैर्पुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्